मंगल हो जाए। आप लोग मोबाइल खोल के इसको रिकॉर्ड कर लो, और जब भी आपको रोज सुबह में उठ के भैरव देव का दर्शन करते हो या दुकान में बैठते हो, उस समय आप इसको अचूक एक बार सुन लो। 6 महीने में आपके हर काम नहीं हो तो मुझे पूछना, मैं भैरव देव के सौगंध से कहता हूं कि ऐसी ये श्लोक है जो आपके काम को सिद्ध कर देता है। आप इसको रिकॉर्ड करके रख लो, हर दिन रोज एक बार सुनो, फिर देखो आपके काम कैसे सिद्ध होते हैं। भैरव आपका मंगल ऐसे करते हैं, नाकोड़ा के राजा कर देंगे आप सबको ताजा। सब रेडी हैं? जो भी दो चार जन रिकॉर्डिंग नहीं कर रहे हैं, उनके जीवन भर का आदत है कि पत्नी को पूछ के ही सब करते हैं। वो अब पत्नी को छोड़ के आए हैं, अब बगैर पूछे क्या रिकॉर्डिंग करें, इसलिए वो चिंता में पड़े हुए हैं। पड़ोसी से ले लेना। बोलो भैरू जी महाराज की। ओम चंड प्रतिचंडम कर द्रुत दंडम कुतरिपुकंडम सौख्यकरं लोकं सुखयन्तं विलसित सन्तं प्रकटीदन्तं नृत्यकरं ढमरुध्वनिमन्तं तरलतरं तं मधुरहसन्तं लोकभरं भज भज भूतेशं प्रकटमहेशं भैरववेशं कष्टहरम्। चर्चित सिन्दूरं रणभुवि दुष्टविदूरं श्रीनिकरं किङ्कणिगणरावं त्रिभुवनपावं कर्मरसावं पुण्यवरं करुणामयवेशं सकलसुरेशं मुक्तसुकेशं पापहरं भज भज भूतेशं प्रकटमहेशं भैरववेशं कष्टहरम्। कलिमलसंहारं मदनविहारं फणिपतिहारं शीघ्रकरं कलुषं समयन्तं परिवृतसन्तं मतचङ्गं तं शुद्धतरं गतिनिन्दितहंसं नरनुतहंसं स्वच्छसुखं धनमुण्डकरं भज भज भूतेशं प्रकटमहेशं भैरववेशं कष्टहरम्। कठिनस्तनकुम्भं सुकृतसुलम्बं कालीडिम्बं खड्गधरं स्मृतभूतपिशाचं स्फुटमृदुवाचं स्निग्धसुखाचं भक्तवरं तनुवाजितदेशं विमलसुदेशं सर्वसुरेशं प्रीतिपरं भज भज भूतेशं प्रकटमहेशं भैरववेशं कष्टहरम्। सकलायुधभारं विदनविहारं विश्वविचारं पृष्ठमलं शरणागतबालं मृगमदबालं सञ्जितकालं श्रेष्ठबलं पदनूपुरदिञ्जं त्रिनयनकञ्जं गुणिजनरञ्जं पुष्टहरं भज भज भूतेशं प्रकटमहेशं भैरववेशं कष्टहरम्। ललिताननचन्द्रं सुमुखवितन्द्रं बोधितमन्त्रं श्रेष्ठवरं सुखिताखिललोकं परिहतशोकं सुप्तिविलोकं पुष्टिकरं वरदाभयहरं करलिततारं शुद्रविहरं तुष्टिकरं भज भज भूतेशं प्रकटमहेशं भैरववेशं कष्टहरम्। संग्रामं प्रकटितभावं विश्वसुभावं ज्ञानपदं रक्तांशुतदोषं परकृतदोषं नाचितदोषं सन्नतिदं कुटिलं भ्रुकुटीकं ज्वरधनवीकं विसरन्द्रीकं प्रेमवरं भज भज भूतेशं प्रकटमहेशं भैरववेशं कष्टहरम्। परिनिर्जितकामं विलसितवामं परमविरामं। योगेशं बहुमद्यपनाथं गीतसुगातं कृष्णसुनाथं वीरेशं कलयन्तमशेषं मृतजनदेशं नृत्यसुरेशं दत्तवरम्। भज भज भूतेशं प्रकटमहेशं भैरववेशं कष्टहरम्। ॐ शां श्रीं शूं श्रीं शां छौं छ श्री क्षेत्रपालाय नाकोड भैरवाय कृष्ण गौरव कांचन दूसर कपिल वर्णाय कालमेघ मेघनाद गिरि विदारण आह्लादन प्रहलादन कंचक गौमक भूषण दुरित विदारण दुरितारि प्रियंकर प्रेतनाथ प्रभृति विंशति भुजा दंडाय भरभर केशाय जटाजूट मंडिताय वासुकी कृत जिनोपविताय तक्षक कृत मेखलाय शेषकृतहाराय नानायुधहस्ताय चिङ्गचरमाभरणाय प्रेतासनाय कुकुर्वागणाय त्रैलोचनाय आनंद भैरवाध्यष्ट भैरव परिवृताय चतुष्षष्टि योगिनी मध्यगताय साक्षी क्षेत्रपालाय नाकोडा भैरवाय आपदुद्धारणाय भटुकाय सर्ववांछित परिपूरकाय मम व्यापारे वृद्धिं कुरु कुरु। सर्वभयं नाशय नाशय सर्वरोगं निवारय निवारय सर्वकष्टं हारय हारय सर्वविघ्नं नाशय नाशय धनधान्यं पूरय पूरय मम जन्म कुण्डली स्थित सर्वदुष्टग्रह दोष निवारणं कुरु कुरु काल सर्पदोष निवारणं कुरु कुरु पितृदोष निवारणं कुरु कुरु कुलदेवता गोत्रदेवता इष्टदेवता आराधना दोष निवारणं कुरु कुरु सर्ववांछितं पूरय पूरय सर्वमंगलं कुरु कुरु। ओम नमो भगवते नाकोडा भैरवाय। ओम फट स्वाहा।